श्रीहरिः श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं श्रीशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेद्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। ॐ श्रीपरमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभुविष्णवे नमः। समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभुविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनुं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् अस्तुवन्तः कं चर्यन्तः प्राप्नुयुः मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्तु नाम सहस्रेण पुरुषः सततोथितः। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन्स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षमस्तु नित्यं सर्वदुःखातिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कृतिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। ये समे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षमस्तवैरचे नरः सदा। परमं यो महत्तेजः परमं यो महत्पतः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे श्रीरूपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुवशत्कारो भूतभव्य भवत्प्रभु भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रयोग्यो अचर्येव च। योगो योगपितां नेता प्रधान पुरुषेश्वरः नारसिंहः वपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुभूतादिनिर्धिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराचो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टास्तविष्ठस्तवीरो ध्रुवः अग्रहा शाश्वतः कृष्णो लोहिता च प्रतदार्णः प्रभूतैस्त्रीककुप्तां पवित्रं मङ्गलं परमम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सूर्येशः शरणं सर्वविश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरचितः वृषाकपिर्मीयात्मा सर्वयोगविनिश्रितः वसु वसुमनः सत्य समात्मा संहितः समा अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनि शुचिश्रवा अमृतः शाश्वतस्थाणुवरारोहो महातपा सर्वगा सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यांगो वेदांगो वेदविक्तवि लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतिः चतुरात्मा चतुर्व्यूः चतुर्दष्टः चतुर्भुजः राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजा अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः
अतीन्द्रिय संग्रह सर्गो धृतात्मा नियमो यमः वेदो वेदः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महादुतिः अनिर्देश्य वपुः श्रीमान मी आत्मा महादृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मशरः शास्ता विश्वात्मा विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्य पराक्रम निमिषो निमिषः सग्विवाचस्पतिरुदारधि अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरण सहस्रमूर्त्वा विश्वात्मा सहस्रशः सहस्रपात् आवर्तनो निवृत्तात्मा समृतः संप्रवर्धन असंवर्तको वहीरनीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वदिग्व विश्वभोग विभु सत्कर्ता सत्कृतः साधुजः नारायणो नरः असंख्येयो प्रमीयात्मा विशिष्ट शिष्ट कृच्युति सिद्धार्थ सिद्धि संकल्प सिद्धिदः सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदर वर्धनो वर्धमानस्य विविक्तः श्रुतिसागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नेकरूपो बृहद्रूपः विविष्ट प्रकाशन ओजस्तेजोदुतिधर प्रकाशात्मा प्रतापन हृदय स्पष्टाक्षरो मंत्रचंद्रा सुभास्कर दुति अमृतांशुद्भावो भानु सस्विन्दु सुरेश्वर औषधम जगतः सेतु सत्य धर्म पराक्रम भूत भव्य भोनाथ कामः कामकृतकान्तः कामः कामप्रदः प्रभु योगादिकृद्गुगावर्तोनेकमायो महासन अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो अविशिष्टः शिष्टेतः शिखण्डी नहुसो वृषा क्रोधः क्रोधकृत्कर्ता विश्वाहु महीधर अच्युत प्रतित प्राण प्राणदो वाशमानुध अपामनिधिरधिष्ठानं प्रमत्तः प्रतिष्ठित अस्कन्धः स्कन्धधरो धुर्यो वर्धो वायुवाहन वासुदेवो बृहद्भानुरादिदेवः पुरन्दर अशोकस्तारणस्तारः सुरः सौरीधरेश्वर अनुकूलः सदावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरवृत् महद्वीरिद्वो वृदात्मा महाचो गरुडध्वज अतुलः सर्वो भीमः समयज्ञो हविहरि सर्वलक्षणलक्षणियो लक्ष्मीमान् स्मृतिञ्जय विचरो रोहितो मार्गो हेतुदामोदरः सः महीधरो महाभागो वेगवान् वितासन उद्भवशो बड़ो देवः श्रीगर्भः परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानः अस्थानदो ध्रुव परदि परमस्पष्टस्तुष्टः पुष्टः सुवेच्छल रामो बिर्जो मार्गो नियो नयो अनय वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तम वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुधोचज ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुं प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधन अनिवर्णास्तविष्टो भूधर्मयूपो महामख नक्षत्रनेमि नक्षत्री क्षम क्षाम शमीयनः यज्ञयुज्यो महेशश्च क्रतुः सत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जित्कोदो विर्बाहो वृदारण स्वापनः स्वपसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्वर्मी सत्सच्चर्मच्छरम् अभिज्ञाता संस्रांशो विधाता कृतलक्षण गभस्तिनेमि सत्वस्थ सिंहो भूत महेश्वर आदिदेवो महादेवो देवेशो देव वृद्ध गुरु
उत्तरो गोपति गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपिन्दो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दासः सात्वतां पतिः जियो विनयिता साची मुकुन्दो अमितविक्रमः अम्भो निधिरन्तात्मा महोदधीशयो अनन्तकः अजो महार्ह स्वाभाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदसि स्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृति महावराहो गोविन्दः सुषेणः कनकाङ्गदी घो गभीरो गहनो गुप्तचक्र गदाधरः वेदास्वाङ्गो अजितः कृष्णो दृढः संकर्षणो अचितः वरुणो वारुणो वृषः पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुध आदित्यो द्योतिरादित्यः सहिष्णुगतिशतमः सुधन्वा खण्डपरशुदारुणो द्रविडप्रदः दिवीक्स्प्रीक्सर्वदृग्व्यासो वाचस्पतिर्योनिज त्रिशामा शामगः सामः निर्वाणं भेषजं विशक् संन्यासकृष्मः शान्तो निष्ठा शान्तिः परायणं सौभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिभिः श्रीवत्सवत्सः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वच्छः स्वङ्गः सदानन्दो नन्दिज्योतिगणेश्वरः विजितात्मा विधियात्मा सत्कीर्ति छिन्न संशयः उदीर्णः सर्वतश्चशुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिविशोकः शोकनाशनः अर्चिस्मानचितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिहावीरः शौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशवः केशवः केशिहा हरिः कामदेवः कामपालः कामिः कान्तः कृतागमः अनिदेश्य वपु विष्णुवीरो अनन्तयो धनञ्जयः ब्राह्मण्यो ब्रह्माकित ब्रह्मा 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 विवर्धनः ब्रह्माविद ब्राह्मणो ब्राह्मी ब्राह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतु महायज्वा महायज्ञो महाहविः अस्तव्यः स्तव्यः स्तोत्रं स्तोति स्तुति स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गति सत्कृति सद्दा सद्भूति सत्यपरायणः सूर्यसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दूर्धरोधपराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सताननः एको नैकः सवः कः किं यत् पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वाराङ्गचन्दनाङ्गदी वीरः विषमयः सुन्यो धृता शिरचलशलः आमानी मानदो मान्यो लोकस्वामी त्रिलोकधिक् सुमेधा मेधजो धन्यः सत्यवेदाधराधरः तेजो विशोधुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहोऽप्यग्रो नैकशिङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो अनिर्वृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविधैः
सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महार्दो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतासो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजी शत्रुतापनः न्यग्रोधोदुम्बरो अस्वस्थचारुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृतभयनाशनः अणुबृहत्कृशः स्थूलो गुणभृनिगुणो महान् अधित्रः सधितः स्वास्यः प्राज्ञवंशो वंशवर्धनः भारकृतकथितो योगी योगिसः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहो वै प्रियकृते प्रीतिवर्धनः विहाय सकति ज्योतिः सुरुचि हुतभुग्विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो अग्रजः अनिविरणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातत्सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृति स्वस्ति स्वस्ति भुक्य स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रमयोजित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः दक्षिणाक्षमिणाम्बरः विदुत्तमो विधभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुः स्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तशीर्जितमन्यो भयापयः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादि भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादि भीमो भीमपराक्रम आधार निलयो धाता पुष्पः स प्रजाग्रह ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणवृत्त प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपति यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्धज्ञकृतज्ञ यज्ञभूयज्ञसाधनः यज्ञान्तक्रीडज्ञगुहान्मन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा चित्सः पापनाशनः शङ्खवृनन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः ॐ नमः इतीरं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्य स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म मधार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजाति प्राप्नुयात् प्रजां भक्तिमान्यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्ना मे तत् प्रकृतेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रेयम् आप्नोति श्रेयः प्राप्नोत्यमुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत वन्दनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाड्यति तरत्यासु पुरुषः पुरुषोत्तमम् अस्तु नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मध्यो वासुदेव परायणः
सर्वपापविशुद्धात्मा याति ब्रह्मां सनातनं न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्म मृत्युजराव्याधि भयं नैवोपजायते इमं स्तवं धियानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्तिः श्रीधृतिः स्मृतिकृतिभिः न क्रोधो न च मात्सर्य न लोभो नाशुभामति भवन्ति कृत्यपुण्यानां भक्तानां पुरुषोत्तमे धौस चन्द्राकर्णछत्रां खं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विरतानि महात्मनः ससूरासुरगन्धर्वसयचोरगराक्षसं जगद्वसे वर्ततेयं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वजनार्दनात् एको विष्णुमहद्भूतं पृथग्भूतान्येकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुव्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते सत्सहस्रायां संहितायां वैयासिक्यामानुषानिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुदिव्यसहस्रनाम स्तोत्रम् हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत् ॐ शान्ति शान्ति शान्तिः।